श्री गुरुभ्यो नमः हरिः ओम ओम नमो भगवते रुद्राय ओम नमस्ते रुद्रमन्यव उतात इषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः यात इष शिवतमा शिवं बभूवते धनुः शिवाशरव्या यातवतया नो रुद्रमृडया याते रुद्रशिवा तनुरघोरापापकाशिनी तया नस्तनुवाशन्तमया गिरिशन्ताभिचाकशीः यामिषं गिरिशन्तहस्ते बिभर्षस्तवे शिवां गिरित्रतां कुरु माहिगुंसेः पुरुषं जगत् शिवेन वचसा त्वा गिरिशाच्चावदामसि यथा नः सर्वमिच्छगत यक्ष्मगं सुमना असत् अद्य वोचदधि वक्ता प्रथमो देव्योऽभिषक् अहेकश्च सर्वाञ्जम्भयन् सर्वाश्च यातु धान्यः असो यस्ताम्रो अरुण उत बभ्रस्व मङ्गलः एचे मागं रुद्राभितो दिक्षश्रिताः सहस्रशो वैशागुं हेड इमहे असव्यो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपादृशन्नदृशन्नुदहार्यः उतैनं विश्वाभूतानि सदृष्टो मृडयाति नः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अथो ये अस्य सत्त्वानोऽहं देभ्योऽकरं नमः प्रमुं च धन्वनस्त्वमुभयोरार्त्नियोर्ज्यां याश्च ते हस्त इषवः पराता भगवो वप अवतत्य धनुस्त्वगं सहस्राक्षशतेषुधे निशेर्यशल्यानां मुखाशिवो नः सुमना भव विद्यं धनुः कपर्दिनो विशल्यो बाणवागम् उत अनेशन्नस्येषव आभुरस्य निषङ्गतिः याते हेतिर्मेढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज नमस्ते अस्त्वायुधाय नातताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथो य इषुधिस्तवारे अस्मन्निधेहितं शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय शङ्कराय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय त्विषेमते पथीनां पतये नमो नमो बभ्रुषाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवेतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तथा विनेक्ष
क्षेत्राणां पतये नमो नमः सोताया हन्त्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नम उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नवेताय धावते सत्त्वनां पतये नमः नमः सहमानाय निर्व्याधिन आव्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिणेस्तेनानां पतये नमो नमो निषङ्गिणशुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चतेस्तायूनां पतये नमो नमो निचे रवे परचरायारण्यानां पतये नमो नमस्रकाविभ्यो जिघाकुं सद्भ्यो मुष्णतां पतये नमो नमोऽसि मध्यो नक्तञ्चरद्भ्यः प्रकृन्तानां पतये नमो नम उष्णीषिणे किरिचराय कुलुञ्चानां पतये नमो नम इषमद्भ्यो धन्वा विभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नम आसेनेभ्यश्च यानेभ्यश्च वो नमो नम स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठभ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नम आव्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमो नम उगुणाभ्यस्त्रगुंहतेभ्यश्च वो नमो नम कृत्सेभ्यो कृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतेभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः शत्रुभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नम इषकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगयभ्यश्वनिभ्यश्च वो नमो नमश्वभ्यश्वपदेभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो मेढुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय
Yasaya Chanamo Brahate Chavarashe Yasaya Chanamo Vraddhaya Chasambradhvane Chanamo Agreyaya Chaprathamaya Chanama Ashave Chajiraya Chanamashigreyaya Chashebhyaya Chanama Urmyaya Chavasvanyaya Chanamasrotasyaya Chadvipyaya Chanamo Namo Jyeshthaya cha Kanishthaya cha Namah Purvachaya cha Parachaya cha Namo Madhyamaya cha Pagalbhaya cha Namo Jaghanyaya cha Budhneyaya cha Namah Sobhyaya cha Pratisaryaya cha Namo Yamyaya cha Kshemyaya cha Namo Urvaryaya cha Khalyaya cha Namah Shlok Yaya cha vasanyaya cha namo vanyaya cha kakshyaya cha namashravaya cha pratishravaya cha nama ashushenaya cha ashurathaya cha namah turaya cha vabindhate cha namo varmine cha varothine cha namo bilmine cha kavachine cha namashrutaya cha shrutasenaya cha Namo Dundabhyaya cha Hananyaya cha Namo Dhrishnave cha Pramrushaya cha Namo Dutaya cha Prahitaya cha Namo Nishangine cha Shuddhimate cha Namaste Kshneshave cha Yudhine cha Namasva Yudhaya cha Sudhanvane cha Namashrutyaya cha Patyaya cha Namah Katyaya cha Nivyaya Yaya cha namasodhyaya cha sarasyaya cha namo nadhyaya cha vaishantaya cha namah upyaya cha vatyaya cha namo varshyaya cha varshyaya cha namo meghyaya cha vidyutyaya cha namah idhriyaya cha tap Yaya cha namo vatyaya cha reshmiyaya cha namo vastavyaya cha vastupaya cha namasomaya cha rudraya cha namastamraya cha runaya cha namah shangaya cha pashupataye cha namah ugraya cha bhimaya cha namo agre vadhaya cha dure vadhaya cha namo handre cha haniyase cha namo vrakshebhyo harikeshebhyo namastaraya namah shambhave cha mayo bhave cha namah shankaraya cha mayaskaraya cha namah shivaya cha shivataraya cha namaste vyaya cha kulyaya cha namah paryaya cha varyaya cha namah prataranaya cha taranaya cha namah ataryaya cha ladyaya cha namah shashpyaya cha phenyaya cha namah sekatyaya cha pravahyaya cha namah erinyaya cha prapathyaya cha namah kegumshilaya cha kshayanaya cha namah kapardine cha tvalastaye cha namo goshtyaya cha grahyaya cha namastalpyaya cha gehyaya cha namah katyaya cha kahvareshthaya cha namo hradayaya cha niveshtyaya cha namah pagam savyaya cha rajasyaya cha namah shushkyaya cha harityaya cha namo lopyaya cha lapyaya cha namah urvyaya cha svurvyaya cha namah parnyaya cha parnashadyaya cha namo paguramanaya cha bhignate cha namah akhidate cha prakhidate cha namo vahirike bhyo devanakam hrudaye bhyo namo vikshenake bhyo namo vachinvatke bhyo namo anirhate bhyo namo amivatke bhyah drape andhasasvate daridrun nilalohita
Esham purushanam esham pashunam ma bherma romo esham kinchana mamata yate rutra shiva tano shiva vishvah bheshaje shiva rudrasya bheshaje tayano mrda jivase imagam rudraya tavase kapardine ekshayadveraya prabhara mahe matim yatha nushyama sattvipade chatushpade vishvam pushtam grame asminna naturam mridano rudrotano mayaskradhekshayadveraya namasa vidhemate yacchanchayoshcha manurayaje pita tadashya matavarudra praneto mano mahantamutamano arbhakam mana ukshantamutamana ukshetam mano vadheh pitaram motamataram priyamanastanavarudraririshah manastoke tanaye mana ayushi mano goshu mano ashveshuririshah viran mano rudrabhamito vadher havashmanto namasa vidhemate aratte gobna utapuro shakne kshayatverayasum namasmete asto raksha ca na adhya ca deva bro yadha ca na sharma yachat vibarha aha stohe shrotam garta sadhayavanam mraganna bhimam upahatno mugram mrda ja ritre rudrastavano anyante asminne vapanto sena aha parino rudrasya hetara vranakto paritveshasya durmatiraghayoh avasthira maghavadhyastanashvamedvastokayatanayaya mridaya medhashtamashivatamashivo nasumana bhava parame vriksha ayodham nidhaya krattim vasana acharapina kambibhrada gahi vikirida vilohita namaste astu bhagavaha yaste sahasragam hetayonyamasmanni vapantutah sahasrani sahasradha bahuvostava hetayah tasamishano bhagavah parajena mukhakrithi sahasrani sahasrasho e rudra adhibhumyam teshakum sahasrayo jane vadhanvani tanmasi asmin mahatyarnave entarikshe bhava adhi nelagrevashyate kantha sharva adah kshamacharah nelagrevashyate kantha divakam rudra upashridah e vrikshesu paspinjara nelagreva vilohitah e bhutanam adhipatayo vishikhasah kapartinah e anneshu vibhidhyanti patreshu pibato janan e patham pathirakshaya ailabhrudaya vyudah e teerthani pracharanti srakavanto nishanginah ya etavantascha bhuyagumsascha disho rudrapitasthire teshakum sahasrayo jane vadhanvani tanmase
नमो रुद्रेभ्यो ए पृथिव्याम् ए एन्तरिक्षे ए दिव्येषामन्नं वातो वर्षमिषवस्तेभ्यो दश प्राचेर्दश दक्षिणा दश प्रतेचेर्दशोदेचेर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृणयन्तु ते यं विष्मो यश्च नो द्वेष्टितं वो भेदधामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्षेयमामृतात् यो रुद्रो अग्नौ यो अप्सु य ओषधेषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तमुष्टिः यस्वशस्वधन्वायो विश्वस्य क्षयते भेषजस्य यक्ष्वामहे सो मनसाय रुद्रं नमोभिर्देवमसुरं दुवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजोऽयं शिवाभिमर्शनः एते सहस्रमयुतं पाशामृत्यो मर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वान् वयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां ग्रन्थिरसि रुद्रो मा विशान्तकः तेनान्नेनाप्यायस्व सदाशिवो ॐ शान्तिश्शान्तिश्शान्तिः ॐ अग्ना विष्णो सजोषसे मा वर्धन्तु वाङ्गिरः युम्नेर्वाजेभिरागतं वाचश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसितिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तं च माधीतं च मे वाक् च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च मोजश्च मे सहश्च मायुश्च मे जरा च मात्मा च मे तनोश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्थानि च मे परागुंषि च मे शरीराणि च मे ज्येष्ठ्यं च माधिपत्यं च मे मन्यश्च मे भामश्च मे मश्च मेऽम्भश्च मे जेमा च मे महिमा च मे वर्मा च मे प्रथिमा च मे वर्ष्मा च मे द्राघुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगत् च मे धनं च मे वशश्च मे त्विषश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमाणं च मे सोक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुखं च मे सुपथं च मरुद्धं च मरुद्धिश्च मे क्लप्तं च मे क्लप्तिश्च मे मतिश्च मे सुमतिश्च मे शं च मे मयश्च मे प्रियं च मे नु कामश्च मे कामश्च मे सोमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भकश्च मे द्रविणं च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संवित्
च मे ज्ञात्रं च मे सोश्च मे प्रसोश्च मे सेरं च मे लयश्च मरतं च मे व्रतं च मे यक्ष्मं च मे नामयश्च मे जीवातुश्च मे दीर्घाय च मे न मित्रं च मे भयं च मे सुखं च मे शयनं च मे शोषा च मे सुदिनं च मे ऊर्च मे सुन्द्रता च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे सग्धिश्च मे सपेदिश्च मे कृशिश्च मे वृष्टिश्च मे जैत्रं च म औद्भिद्यं च मे रजश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे बहु च मे भूयश्च मे पूर्णं च मे पूर्णतरं च मे क्षितिश्च मे कोयवाश्च मेऽन्नं च मे क्षुच्च मे व्रीहयश्च मे यवाश्च मे माशाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवश्च मेणवश्च मे श्यामकाश्च मे नीवाराश्च मे अश्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे सीसं च मे त्रपुश्च मे श्यामं च मे लोहं च मेऽग्निश्च म आपश्च मे विरोधश्च म औषधयश्च मे कृष्टपत्यं च मे कृष्टपत्यं च मे ग्राम्याश्च च मे पशव आरण्याश्च यज्ञेन कल्पन्तां पित्तं च मे पित्तश्च मे भूतं च मे भूतिश्च मे वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च म एमश्च म इतिश्च मे गतिश्च मे अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे धाता च म इन्द्रश्च मे विष्णुश्च म इन्द्रश्च मेऽश्विनौ च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च म इन्द्रश्च मेऽन्तरिक्षं च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे मूर्धा च म इन्द्रश्च मे प्रजापतिश्च म इन्द्रश्च मे अगुंशुश्च मे रश्मिश्च मे दाभ्यश्च मेधिपतिश्च म उपागुंशुश्च मेऽन्तर्यामश्च म ऐन्द्रवायवश्च मे मैत्रावरुणश्च म आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थे च म आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मरुतग्रह श्च मे दिग्राह्याश्च म ऐन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्पतेयाश्च मे माहेन्द्रश्च म आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पात्नीपतश्च मे हार्योजनश्च मे इद्मश्च मे बर्हिश्च मे वेदिश्च मे धिष्णयाश्च मे श्रुचश्च मे चमसाश्च मे ग्रावाणश्च मे स्वरवश्च म उपरवाश्च मे धिषवणे च मे द्रोणकलशश्च मे वायव्यानि च मे पूतभृच्च म आधवनीयश्च म आग्नेयेभ्यं च मे हविर्धानं च मे ग्रहाश्च मे सदश्च मे पुरोडाशाश्च मे पचताश्च मे बभृथश्च मे स्वगाकारश्च मे
अग्निश्च मे घर्मश्च मे ऋकश्च मे सूर्यश्च मे प्राणश्च मेश्वमेधश्च मे पृथिवी च मे तिथिश्च मे तिथिश्च मे द्यौश्च मे शक्वरे रङ्गुलयो दिशश्च मे यज्ञेन कल्पन्ताम् ऋक्च मे साम च मे स्तोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मरुतुश्च मे व्रतं च मे होरात्रयोर्वृष्ट्या बृहद्रथन्तरे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे त्रिविश्च मे त्रिवी च मे दित्यवाच्च मे दित्योही च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाच्च मे तुर्योही च मे पष्ठवाच्च मे पष्ठौही च मरुक्षा च मे वशा च मर्षभश्च मे वेहश्च मे नग्वान् च मे धेनुश्च म आयुर्यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पताम् अपानो यज्ञेन कल्पताम् व्यानो यज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पताम् श्रोत्रै यज्ञेन कल्पताम् मनो यज्ञेन कल्पताम् वाग्यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पताम् एका च मे त्रिस्रश्च मे पञ्च च मे सप्त च मे नव च म एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च म एकविगुंशतिश्च मे त्रयोविगुंशतिश्च मे पञ्चविगुंशतिश्च मे सप्तविगुंशतिश्च मे नवविगुंशतिश्च म एकत्रिगुंशच्च मे त्रयस्त्रिगुंशच्च मे चतस्रश्च मेऽष्टौ च मे द्वादश च मे षोडश च मे विगुंशतिश्च मे चतुर्विगुंशतिश्च मेऽष्टाविगुंशतिश्च मे द्वात्रिगुंशच्च मे षट्त्रिगुंशच्च मे चत्वारिगुंशच्च मे चतुश्चत्वारिगुंशच्च मे अष्टाचत्वारिगुंशच्च मे वाजश्च रसवश्चापिजश्च क्रतुश्च सुवश्च मूर्धा च व्यश्नेयश्चान्त्यायनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च ॐ इडा देवहोर्मनुर्यज्ञनीर्बृहस्पतिरुक्था मदानिषगुंसि षद्विश्वे देवाः सोऽक्तवाचः पृथिवीमातर्मामाहिगुंसेर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमदीं देवेभ्यो वाच मुद्यासगं शुश्रोषेण्याम् मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरो नुमदन्तु ॐ शान्तिश्शान्तिश्शान्तिः हरिः ॐ।